श्री व्यंकटेश स्तोत्र। व्यंकटेशो वासुदेवः प्रद्युम्नो मितविक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च। जनार्दन पद्मनामो व्यंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः। गोविन्दो गोपतिः कृष्णः केशः गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः। श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः। श्रीनरसिंहो महासिंहसूत्रकारः पुरातनः। रमानाथो महारभता मधुरः पुरुषोत्तमः। चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः। श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः। श्रीरामो रामभद्रश्च भवबन्धेकमोचकः। भूतवासो गिरावासः श्रीनिवासः श्रियः पतिः। अच्युतानन्दगोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः। इतीन्द कीर्तितं यस्य विष्णोरमिततेजसः त्रिकालेः पठे नित्यं पापं तस्य न विद्यते। राजद्वारे पठेद घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचनः। अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत्। रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात्। यद्यदिष्टतं लोके तत्प्राप्यते संशयः। ऐश्वर्यराजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वेश्वरप्रदं नृणां सर्वमङ्गलकारकं। मायावी परमानन्द त्यक्त्वा वैकुण्ठमुक्तं स्वामी पुष्करिणीतीरे रमया सह मोदते। कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। श्रीनिवासाय ते नमः। श्रीकृष्णार्पणमस्तु।